वेलकम टू ईपीजी पाठशाला ईपीजी पाठशाला कृते सर्वे स्वागत ब्रूम मम नामधेय जे रामकृष्ण तिरुपतिस्थ राष्ट्रीय संस्कृत विद्यापीठ से व्याकरण विभागे आचार्योस्मि संप्रति नवान्हिक महाभाष्यस्य प्रथमान्हिकस्य

विरचितायाम् अष्टाध्याय्याम् अष्टौ अध्यायाः सन्ति अत एव अष्टाध्यायी इति व्यवहारः अष्टौ अध्यायाः परिमाणम् अस्याः इति प्रत्यध्यायं चत्वारः पादाः इति अष्टसु अध्यायेषु मिलित्वा द्वात्रिंशत् पादाः सन्ति तत्र सम्पूर्णायाः अष्टाध्याय्याः उपरि भगवता पतञ्जलिना महाभाष्यं प्रणीतं तत्र द्वात्रिंशतिपादेषु आद्यः पादः यः वर्तते तस्य यन्महः तस्य नवाह्निकभाष्यम् इति व्यवहारः वर्तते नवभिः अहोभिः निरवृतम इत्यर्थ एतेषु नवसु आन्हिकेषु प्रथमम् आन्हिकं पशपशानेकं इत्यविधियते यद्यपि अष्टसु अध्यायेषु द्वात्रम पादाः सन्ति किंतु इतरेषां एकत्रम शत అన్హికే నా ఆదే ఆన్హికే అంశా తే అంశా ఇవ శాస్త్రే ప్రవృత్యర్థం వ్యాకరణ శాస్త్రే ప్రవృత్ అోదయ అతవే అస పస్పషానికం నామ పస్పశాన ఉపోద్ఘాత అ पस्पशा इति शब्दस्य व्यवहारः माघकाव्ये कृतः यथा अनुत्सूत्रपदन्यासा सद्वृत्तिस्सन्निबन्धना शब्दविद्येवनो भाति राजनीतिरपस्पशा इति यथा अनुत्सूत्रपदन्यासा इत्युक्ते न्यासः इति व्याख्यानद्वयं विना सूत्रार्थः नाम काशिकावृत्तिग्रन्थः यथा अस्माभिः न ज्ञायते एवम् अपस्पश पस्पशारहित नाम आदौ पस्पशान्धिकस्य ज्ञानं भवति चेदेव पदमञ्जर्याः न्यासस्य तद्वारा काशिकावृत्तयस्य ज्ञानं भवति

प्रधानः अंशः भवति गूढचराणां तत्र स्थितिः इति अनया रीत्या कविना माघेन पपशा शब्दः अत्र वर्तते वर्त आहे एच्या व्याकरणशस्त्रे एतावत्पर्यन्तं ये ये अंशाः विचारिताः तेव अंशा संप्रति स्थूलत अस्मिन् पाठे विचारिष्यन्ते यथा महाभाष्ये भगवत पतंजलि मुखारविंदा निसृत आद्यमिदं वचनं भवति अथ शब्दानुशासनम् नव पशा के ये ये विचारते सर्वे इदानीं स्थूलतः पुनरेकवारम् अस्माभिः वीक्ष्यन्ते अधशब्दानुशासनम् इत्यत्र अधशब्दः अधिकारार्थबोधकः अधिकारः नाम प्रस्तावना शब्द शब्दा शब्दा नाम शब्दानाम् अनुशासनं क्रियते इत्यर्थः एतावता अधशब्दस्य अर्थः वर्णितः शब्दानुशासनम् इति वर्तते तत्र शब्दानाम् अनुशासनम् अनुशिष्यन्ते अर्थात् असाधुशब्देभ्यः विविच्य साधुशब्दाः प्रदर्श्यन्ते अनेन इति व्युत्पत्त्या व्याकरणपर्यायः अनुशासनशब्दः तथा च शब्दानाम् अनुशासनं शब्दानुशासनम् इति षष्ठी तत्पुरुषः कर्मणि षष्ठी साधुशब्दज्ञानविषयकमिदं शब्दानुशासनम् आरभ्यते अदशब्दस्य प्रारंभ इत्यर्थ इत्युक्तम् तेज शब्दाः गौः हस्ती इत्येवमाद्याः लौकिकाः एवं वैदिकाः भवन्ति शन्नोदेर्भिष्टये देवर्भिष्टये इषे त्वोर्जेत्वा अग्निमीले पुरोहितम् अग्नायाः वीतये इत्यादयः संबंधश्च अधिकारी च विषयश्च प्रयोजनम् ग्रन्थादौ तेन वक्तव्यं तस्माच्छास्त्रं प्रशस्यते इति सर्वस्यापि ग्रन्थस्य अध्ययनवेलाया इदं चतुष्टयम् अवश्यं द्रष्टव्यं भवति अस्यैव अनुबन्धचतुष्टयम् इति व्यवहारः तद्रीत्या महाभाष्याख्यस्य ग्रन्थस्य अध्ययनवेलायां किमनुबन्धचतुष्टयम् इत्युक्ते शब्दज्ञानं प्रयोजनम् आदौ प्रयोजनं द्रष्टव्यम् अत्र प्रयोजनं किम् इत्युक्ते शब्दज्ञानं प्रयोजनम् एवं द्वितीयः अंशः विषयः अत्र शास्त्रज्ञानं विषयः तृतीयः अंशः अधिकारी कः अधिकारी शास्त्रजिज्ञासुः अधिकारी सम्बन्धः कः प्रतिपाद्यप्रतिपादकभावसम्बन्धः इत्येवं रीत्या अनुबन्धचतुष्टयम् अस्य ग्रन्थस्य वर्णितं शब्दानुशासनस्य प्रयोजनानि रक्षादीनि आदौ उक्तं शब्दानाम् अनुशासनं क्रियते इत्युक्ते शब्दानुशासनं व्याकरणस्य प्रयोजनं तस्य शब्दानुशासनस्य पुनः प्रयोजनानि भवन्ति रक्षादीनि

ము ముఖ్య ప్రయోజనాని గౌణ ప్రయోజనాని త్రుజనాని పంచక్షోహాగమలఘ్వసందేహ ప్రయోజనం ఇది గౌణప్రయోజనాని త్రయోదశ తే సురా దుష్ట శబ్ద ఇదధీతం ఇత్యాకం ఏ తాత పునః ఉంది శబ్దస్ కం లక్షణం ద్విధం లక్షణం ఏదైనా శాస్తాంగూలకగుతృషాణం సంపత్తి సహ శబ్ద అథవా

नाम यस्य कस्यचित् शास्त्रस्य यस्य कस्यचित् कर्मणो वा यावत् प्रयोजनं नोक्तं तावत् केन वा तच्छास्त्रं स्वीक्रियते केन वा तत्कर्म अनुष्ठीयते अतः शास्त्राध्ययनं वा भवतु कस्यचित् कर्मणः आचरणं वा भवतु आदो तत् शास्त्राध्ययनस्य प्रयोजनं किं तस्य तस्य कर्मणः प्रयोजनं किम् इति

अन्ये इच्छा विषय गौण प्रजन यथा भोजन भोजनशयनाक वस्तु मुख्य प्रयोजन इत्युक्ते सुखभोगः सुखभोगः नाम कथे भोजन सुखप्राति शयन सुखप्राप्ति सुख प्रयोजनेच्छया जन्यत्वात् भोजनशयनादीनां गौणप्रयोजनत्वेन व्यवहारः अस्ति रक्षोः इति शब्दानुशासनस्य मुख्यप्रयोजनानि पञ्च रक्षार्थं वेदानाम् अध्येयं व्याकरणं मन्त्राणाम् ऊहार्थम् अध्येयं व्याकरणं ब्राह्मणेन निष्कारणो धर्मश्चो वेदोऽध्येयो ज्ञेयः इति आगमः ब्राह्मणेन अवश्यं शब्दाः ज्ञेयाः इति श्रुतिः तत्र लघु उपायः व्याकरणम्

तेऽसुराः दुष्टशब्दः शब्दः यदधीतं यस्तु प्रयुङ्क्ते अविद्वांसः विभक्तिं कुर्वन्ति यो वा इमां चत्वारि उतत्वः त्वः सारस्वतीं दशम्यां पुत्रस्य सुदेवो असि वरुणा इत्येवं त्रयोदशगवणप्रयोजनानि तत्र कानि पुनः शब्दानुशासनस्य प्रयोजनानि इति प्रश्ने पञ्चमुख्यप्रयोजनानि ततः तेऽसुराः इत्यारभ्य

త్వరా సీతి త్వరిత వక్తి నామ అధ్యాపకాధ్యయనం క్రియేదీ అధ్యాపకాయ వేదాన్నో వైదికాశబ్దా జ్ఞాత మమ మే ఆవయో నో అస్మాకం నే అస్కం వేద వైదికా జాతం

सामान्यसूत्रम् अपवादसूत्रमिति प्रकल्प्य लक्ष्याणि साधनीयानि इत्युक्त्वा तत्र दृष्टान्तः उक्तः यथा कर्मण्यण् इति सूत्रं शब्दानां सिद्धिः कथं लाघवेन लघुना उपायेन भवति इत्युक्ते यथा कुम्भकारः इति शब्दः अत्र कुम्भ अम् कुम्भम् इति कर्मोपपदपूर्वकातु डुकुरीङ्करणी इत्यस्मात् धातोः कर्मण्यनिसूत्रेण अण्प्रत्यये कुरुदन्तप्रक्रियायां कुम्भकारः इति भवति एवं तस्य अपवादसूत्रं भवति यथा आतोनुपसर्गे कः इति नाम आकारान्तः यः धातुः भवति उपसर्गरहितः तत्र तु कप्रत्ययो भवति इत्यमुं रीत्या एकं सामान्यसूत्रं तदनन्तरम् एकं विशेषसूत्रम् इत्यं रीत्या सर्वत्रापि तत्तत् सामान्यसूत्ररूपम् उपायम् एवम् अपवादसूत्ररूपमुपायञ्च आश्रित्य शब्दाः साधनीयाः इति तत्र उपायः प्रदर्शितः अनन्तरम् अन्यः प्रधानः अंशः किं वैयाकरणानां मते जातिः पदार्थः उत द्रव्यम् इति नमा नैयायिकानां मते मीमांसाकानां मते ततन् मते यथा मीमांसाकानां जातिः पदार्थः एम् तत्र नैयायिकานं द्रव्यं उदाहरतः इत्येव ऋते अत्र व्याकरणानां मते तत शब्देन किम जाते हे भानं भवति भा। वा नम जाते हे स्पीकरः भवति वा व्यक्ति वा चेत् उभयमपि पदार्थत्वेन स्वीक्रियते कथम् अत्र प्रमाणमुक्तं जातिः पदार्थः इत्यत्र प्रमाणं भवति जात्याख्यायामेकस्मिन् बहुवचनमन्यतरस्याम् इति सूत्रं यथा ब्राह्मणः पूज्यः ब्राह्मणाः पूज्याः ब्राह्मणः पूज्यः इति एकवचनान्ते प्रयोगे तस्य शब्दस्य ब्राह्मणशब्दस्य जातिवाचकत्वेन विकल्पेन बहुवचनं भवति एकस्मिन्नपि ब्राह्मणे ब्राह्मणा पूज्यः द्विकल्पेन बहुवचनं भवति इति सूत्रं वयं किञ्चित् परिशीलयामश्चेत् ज्यात्याख्यायाम् इत्युक्तम् अतः जातिः पदार्थः एवं द्रव्यं पदार्थ इत्यत्र प्रमाणं भवति सरूपाणाम् एकशेष एकविभक्तौ इति सूत्रं यथा रामः रामौ रामाः द्वौ रामौ एवं बहवः रामाः इत्युक्ते यावन्तो अर्थास्तावन्तः शब्दाः इति यदा द्वौ रामौ विवक्षितौ तर्हि राम रामौ इति वक्तव्यं यदि बहवः रामाः अस्माकं विवक्षिताः तदानीं राम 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 रामाः इत्येवं रीत्या वक्तव्यं किन्तु लोके कुत्रापि एवं रीत्या प्रयोगः नास्ति अतः तत्र किं क्रियते स्वरूपाणामेकशेषविभक्तौ सूत्रमाश्रित्य

ಪುನಃ ಅಯಮೇಕ ಅಂಶ ನಮ್ಮ ಕ್ರಮ ಯೇ ಯೇ ಅಂಶ ಅಚಾರಿತ ತದರ್ಶನ ಕ್ರಿಯೆ ತಾರೀಯತೆ ಭಗವತ ವಾರ್ಕೃತ ಪ್ರೋಕ್ತ ಸಿದ್ಧ ಶಬ್ದರ್ಥಸಂಧೆ ಸ್ಥಿತೆ ಕಶ್ನ ಭಾಷ್ಯ ಅಸ್ತಿ ಭಗವತ ಪೃಷ್ಟಾ ನೋಚೇದು इत्युक्ते किं शब्दार्थसम्ब न केवलं शब्दानां शब्दार्थसम्बन्धानां भगवान् पाणिनिः किं स्रष्टा उत स्मर्ता इति प्रश्नः कृतः तदानीम् उक्तं सिद्धे शब्दार्थसम्बन्धे इति नाम शब्दे सिद्धे सति अर्थे सिद्धे सति सम्बन्धे सिच्च सिद्धे सति भगवतः पाणिनिराचार्यस्य सूत्राणि प्रवृत्तानि इति अत्र सिद्ध शब्द से कहा अर्थ इत्युक्ते सिद्धा द्यौ सिद्धा पृथ्वी इत्यादि प्रयोगानुसारेणा सिद्ध नित्यपर्यायः नित्य पर्याय शब्दार्थ संबंधे इत्यत्र समाहार द्वंद्व एवं स्थित सिद्धे शब्दार्थ संबंधे इत्यत्र सिद्ध भवता उच्यते किंतु लोके सिद्ध शब्द अनित्य पर्याय वाची इत्युक्ते सिद्धः सूपः सिद्धा यवागुः आदिषु प्रयोगेषु सिद्धशब्दः अनित्यपर्याये अतः सिद्धे शब्दार्थसम्बन्धि इदानीं शङ्कायाति किम् अत्र वार्तिके सिद्धशब्दः नित्यपर्यायः उत अनित्यपर्यायः इति अत्र उक्तं सिद्धशब्दः नित्यपर्याये एव इत्यत्र बहूनि प्रमाणानि प्रदर्शितानि तदुपरि अन्ते पूर्वपक्षिणा शङ्का कृता किं भोः सन्दिग्धार्थकस्य एतादृशस्य सिद्धशब्दस्य प्रयोगापेक्षया नित्ये शब्दार्थसम्बन्धे इत्येव कुतः नोच्यते इति तत्र प्रश्नः कृतः तत्र समाधानमुक्तं मङ्गलार्थम् माङ्गलिकः आचार्यः महतः शास्त्रौघस्य मङ्गलार्थं सिद्धशब्दं ಆದವು ಪ್ರಯುಂಕ್ತೆ ಸತ್ಯಂ ನಿತ್ಯಶೋ ಪ್ರಯೋಕ್ತ ಶಕ್ಯತೆ ಕಿಂತು ಅಯಂ ಸಿಶ ಮಂಗಳರ್ಥಕ ಅಂಗಳಾೀನ ಶಾಸ್ತ್ರ ಪ್ರಧನ್ ವೀರಪುರುಷಾಂತ ಆಯುಷ್ಮತ್ಪುರುಷಾಚ್ಯೇತ ಸಿದ್ಧಾರ್ಥ ಯಥ ಸ್ಯುಶ ಮಂಗಳರ್ಥ మంగళాదీని శాస్త్రాన్ని ప్రతం దిన భగవత వార్తికార్యం ఇదం వచనం సిద్ధే శబ్దార్థ సంబంధి అత మంగళాోయం శబ్ద అత్ర మంగళం ప్రయోజనం అసి ఇ మంగళశబ్దా ప్రయోజనం ఇది సూత్రేణ ఠై ప్రత్యయే ప్రత్యేక

అనిత్యా పదార్థాన్ని ఘటం యథాఘటం కార్యమన కరిష్యామిది వైయాక కష్టన పురుష కుంభకారస గృహం గత తం పృచ్చతి ఘటమేకం కురు కల కార్యం అనైన కరిష్యామి కురు ఘటం ఇత్యుక్తే ఘట అని अत एव तस्य निर्माणं कर्तुं शक्यते इति तद्वत् यः कोपि शब्दानां प्रयोक्ता वैयाकरणस्य गृहं गत्वा भोः शब्दानुकुरु अहं प्रयोक्षे इति न वदति कुतो न वदति इत्युक्ते शब्दानां नूतनतया निर्माणं नैव भवति अतः शब्दानुकुरु इति सः न वदति तेषां नित्यत्वात् शब्दाः यदा नित्याः

कथं वा युज्यते अवश्यं दृष्टांतः अवश्यकः किंतु शास्त्रीयः दृष्टांतः उच्यत कथं लौकिक दृष्टांतः इति चेत् लोकतोर्थ प्रयुक्ते शब्द प्रयोगे शास्त्रेण धर्म नियमः सत्यं लोकतः एव ज्ञातुं शक्यते शास्त्रं किमर्थं इत्युक्ते तर्हि शास्त्रस्य आवश्यकता इत्युक्ते धर्मनियमाय शास्त्रं यथा तत्र दृष्टान्तः उक्तः क्षुत्प्रतिघातार्थं भक्षणं भवति तदर्थं यत्किञ्चित् भोक्तुं शक्यते नाम निवारणार्थं क्षुधायाः निवारणार्थं तत्र अभक्ष्यो ग्राम्यकुक्कुटः इत्युच्यते आरण्यः भक्ष्यः इति ज्ञायते अभक्षो ग्राम्यकुक्कुटः इत्युक्ते ग्राम्यकुक्कुटः न भक्षणीयः इत्युक्ते आरण्यः भक्षयितुं योग्यः इति एवम् साधुशब्दैः असाधुशब्दैश्च अर्थबोधस्य समानत्वेपि यथा तत्र भक्षणम् इत्युक्ते ग्राम्यकुक्कुटादीनां भक्षणमपि भवितुमर्हति आरण्यस्यापि कुक्कुटस्य भक्षणं भवितुमर्हति किन्तु अभक्षो ग्राम्यकुक्कुटः इत्यनेन नियमः क्रियते आरण्ये भक्ष तद्रीत्या अर्थबोधः साधुशब्दैरपि भवति असाधुशब्दैरिपि भवति तत्र साधुशब्दैरेव अर्थः अभिधेयः न असाधुभिः एवं क्रियमाणम् अभ्युदयकारि भवति इति नियमः क्रियते एवञ्च नियमार्थमिदं शास्त्रम् इति सिद्धम् अनन्तरम् अन्यः अंशः प्रयोगमूलकं हि व्याकरणं प्रयुक्तानाम् अन्वाख्यानम् अत्र क्रियते यथा रामः इति वा भवतु शुद्ध्युपास्य इति वा भवतु गच्छति इति वा आयाति एवं रीत्या किन्तु एते सर्वे प्रयोगे सन्ति किन्तु ऊषा तेरा चक्रापेचा इत्यादयः शब्दाः लोके कुत्रापि न प्रयुज्यन्ते शास्त्रप्रक्रियादृष्ट्या तु एते सन्ति कथमिदं युज्यते इति आक्षेपः कृतः तत्र समाधानमुक्तम्

प्रयोग अन्वेषणं कर्तव्यम् इति चोदयति भगवान् भाष्यकारः अनन्विष्य न सन्ति एते शब्दाः इति कथं साहसमेव बहूना अभ्यासः भवति अयं शब्दः असाधुरेव कुत्रापि प्रयोगः नास्ति कुत्रापि प्रयोगः नास्ति इति वक्तुम् अस्माकम् अधिकारः नास्ति यतोहि पूर्वमुक्तं सप्तद्वीपवसुमती त्रयोभेदः साङ्गस्य अतः अवश्यं अस्माभिः ग्रन्थाः अन्वेषणीयः तदनन्तरं नसन्धिशब्दाः इति वक्तुं शक्यते किमपि अनन्विष्य न सन्धिशब्दः इति कथनं साहसमात्रमेव इत्ययं प्रघटकः किं करोति इत्युक्ते अध्येतॄणां प्रोत्साहनाय भवति अयं प्रघट्टकः तदनन्तरं शब्दस्य ज्ञाने धर्मः उत प्रयोगे इत्यंशः तत्र विचारितः एक शब्द सम्यग्ज्ञाद शुष्टु प्रयुक्त शास्त्रणद स्वर्गीय लोके कामदुग्ध भवति इति श्रुतिह अस्ति तत्र किम शब्दस्य ज्ञाने धर्मः आयति वा उत शब्दस्य साद शब्दस्य प्रयोगे धर्मः वा इति संशयः प्रदर्सितः आदो तत्र उक्तं शब्दस्य ज्ञाने धर्मः इति किन्दो शब्दस्य ज्ञाने धर्म स्वीकारे केषां दोषाः सन्ति इत्युक्त्वा सः पक्षः तर्हि कः पक्षः स्वीकृतः इत्युक्ते शब्दप्रयोगे धर्मः इति पक्ष तत्रापि केचन दोषाः उक्ताः अनन्तरं किमुक्तं के न केवलं शब्दस्य ज्ञाने धर्मः न केवलं साधुशब्दस्य प्रयोगे धर्मः किन्तु साधुशब्दज्ञानपूर्वके प्रयोगे धर्मः तत्तुल्यं वेदशब्देन इति प्रतिपाद्य अन्ते उक्तं अथवा पुनरस्तु ज्ञाने एव इति पक्षं समर्थ्य कूपकारकदृष्टान्तेन अत्र पक्षे प्राप्ताः दोषाः वारिताः एतावत् किं जातं शब्दस्य ज्ञाने धर्मः तप्रयोगे इत्युक्ते साधुशब्दज्ञानपूर्वके प्रयोगे धर्मः इति पक्षः अभ्युपगतः एवं केवलं साधुशब्दज्ञानेऽपि धर्मः इत्यपि पक्षः भगवता भाष्यकृता अङ्गीकृतः इति शब्दस्य ज्ञाने प्रयोगे इत्ययं प्रघटकः अपि अत्र मुक्षः भवति एवं व्याकरणशब्दार्थः कः इति नाम बहुत्र यथा कृस्रं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः इत्यत्र व्याकरणम् इति इत्य। श्रूयते प्रधान षट्स्वङ्गेषु व्याकरणम् इत्येवं लोके तत्तत्प्रयोगेषु बहु వ్యాకరణ వ్యాకబ్దం అకరణశబ్దస్ అర్థ తత్ర సమాధానముక్తం కం పునః వ్యాకరణనామ సూత్రం సూత్రం వ్యాకరణం స్వీక్రీయమాణే కేచన దోషా ఉకరణనామ సూత్రమితి నవాలి తర్హి వ్యాకరణం శబ్ద వ్యాకరణం బ్రూము ತತ್ರ ದೋಷ ಸಂತ ಇಲ್ಲಿ ಹೇತಕ್ಷಣೆ ವ್ಯಾಕರಣ ಪಕ್ಷ ಸಿದ್ಧಾಂತದ ತದನಂತರ ಸೂತ್ರಮ್ಯಾಕರಣ ಭವಿಮರ್ಹತಿ ರೀತಿಯ ನಮ ಆಗುಕ್ತ ಲಕ್ಷಲಕ್ಷಣೆ ವ್ಯಾಕರಣ ಅನಂತರ ಸೂತ್ರವ್ಯಾಕರಣ ತೋಷಾ ಆಗುತ್ತ ಕೋವಿ ದೋಷ ನ సూత్రేష్ తర్వం ఎద్వృత్త వార్తికే ఇవన సూత్రాదేవ సూత్రదే బతి వ్యవస్థ పృత ఎం నామ వ్యాకరణం వ్యాకరణంక్షలక్షణే వ్యాకరణం అథవా సూత్రమే వ్యాకరణం పక్ష తత్ర నిర్ధారి అస్తి అనంతరం వర్ణసమామ్నాయ క ఆవశ్యకత अत्र ऐण् इत्यादीनि चतुर्दशमाहेश्वरसूत्राणि सन्ति एतेषु माहेश्वरसूत्रेषु अकारादयः वर्णाः उपदिष्टाः वर्णानां ज्ञानार्थं केवलम् इमानि सूत्राणि अनावश्यकानि कुतः इत्युक्ते लोके मातृकापाठः इति यः प्रसिद्धः वर्तते तत एव वर्णानां ज्ञानं सिद्ध्यति अतः व्याकरणशास्त्रस्य परमं लक्ष्यं किम् इत्युक्ते साधुशब्दज्ञानम् इदानीम् ऐ उण्ड् रोल् केवम् इत्येवं रीत्या कस्यचन शब्दस्य साधुत्वं शब्द अबोध्यते शब्द साधु अतः व्यर्थोऽयं नायः इत्याक्षेपः कृतः तदानीं त्रीणि प्रयोजनानि तत्र प्रोक्तानि यथा ವೃತ್ತಿಮವರ್ ಉಪದೇಶ ಅನುಬಂಧಕರ ಉಪದೇಶ ಇಷ್ಟಬುಧ್ಯರ್ಥದೇಶ ಪ್ರೋಕ್ತ ಅದ್ಯ ಆಧ್ಯ ಪ್ರಯೋಜನದೇ ಕೋಪಿ ಆಕ್ಷೇಪ ನೋತ್ ತೃತೀ ಪ್ರಯೋಜನೆ ಇಷ್ಟಬುಧ್ಯರ್ಥನೋಪದೇಶ ಕೇಚನ ಆಕ್ಷೇಪ ಕೃತು ते आक्षेपाः सर्वेपि समाहिताः इति हेतोः वर्णसमाम्नायस्य त्रीणि प्रयोजनानि सन्ति इति तत्र निर्धारितं सिद्धान्तितम् एतावता अस्य पाठस्य सारः कः इत्युक्ते व्याकरणशास्त्रे ये ये मुख्यसिद्धान्ताः सन्ति ते सर्वेपि सिद्धान्ताः अस्पिन आन्हिके अर्थात प्रथमान्हिके अर्थात पश्पशान्हिके विस्तरेण विचारिता कथम इत्युक्ते यदि इत्य। पूर्व मुक्तया रीत्या व्याकरण प्रयोजनानि कानि नमः द्विविधानि मुख्य प्रयोजनानि गौण प्रयोजनानि एवम्

పునరావృత్తి సంపన్న ఏత్యకే మహాభాష్యే ప్రథమం ఆన్య్యకం సమాప్తం ఇది శ